श्री हयग्रीवाय नमः। श्री गुरुभ्यो नमः। हरि ओम। वाङ् मे मनसि प्रतिष्ठिता, मनो मे वाचि प्रतिष्ठितम्। आव्याये महेति वेदस्य महानी स्तः, श्रुतं मे मा प्रभासीः। अनेनातीतेन अहोरात्रान् सन्दधामि, हृदं वदिष्यामि, सत्यं वदिष्यामि। तन्मामवतु, तद्भक्तारमवतु। अवतु माम्, अवतु भक्तारम्, अवतु भक्तारम्। ॐ शान्ति शान्ति शान्तिः। प्रथमखण्डः आत्मा वायुमेकमेवाग्रहासीत्, नान्यत् किञ्चन विशत्। शरीरशतलोकान् सृजायि, स इमान् लोकान् सृजत। अम्भो मरीचिर्मरुमापः, ततो बह्वयेन दिवव्यो प्रतिष्ठा। अन्तरिक्षं मरीचयः, पृथिवीं या अधस्तात्ता आपः। सदैवेतु लोका लोकपालान् सृजायि, सोऽहृदयेव पुरुषसहस्रहृद्यामोच्छयत। तमभ्यतमस्तस्यापि तप्तस्य मुखं निरविद्यत यथाण्डम्। मुखात् वाग्वाचो मध्यनासिके निरविद्येत। नासिकाभ्यां प्राणः प्राणात् वायुः, अक्षिणे निरविद्येत। अक्षिभ्यां चक्षुषादित्यः, कर्णो निरविद्येत। कर्णाभ्यां श्रोत्रं श्रोत्रादिशः, त्वन्निरविद्यत। त्वचो लोमानि ओषधिवनस्पतयो हृदयं निरविद्यत। हृदयान् मनो मनसश्चन्द्रमाः, नाभिर्निरविद्यत। नाभ्यामनो मानात् मृत्युः, शिष्टं निरविद्यत। शिष्टान्वेतो वेदस आवः। इति प्रथमः खण्डः। अथ द्वितीयः खण्डः। ताः देवताः सृष्टास्मिन् महत्यर्णवे प्राभवन्, तमशनाविकाराभ्यामप्रवर्तत। ताः ब्रुवन् आयतनं न प्रजानीः, यस्मिन् प्रतिष्ठिता अन्नमदामेति। ताभ्यो गामानयत्, ता अब्रुवन् गवैनोऽयमलमिति। ताभ्यो अश्ववानयत्, ता एना अब्रुवन्न वैनोऽयमलमिति। ताभ्यः पुरुषवानयत्, ता अब्रुवन् सकृतं वदेति। पुरुषो वा सकृतं, ताभ्यविद्यायतनं प्रविशति। अग्निर्वाग्भूत्वा मुखं प्राविशत्, वायुर्नाणो भूत्वा नासिके प्राविशत्। आदित्यश्चक्षुर्भूत्वा अक्षिणिः प्राविशत्। दिशश्रोत्रं भूत्वा कर्णो प्राविशत्। औषधिवनस्पतयो लोमानि भूत्वा त्वचं प्राविशत्। चन्द्रमा मनो भूत्वा हृदयं प्राविशत्। मृत्युर्वाणो भूत्वा नाभिं प्राविशत्। आपोयनो भूत्वा शिष्टं प्राविशत्। तमीश्वरवशना पिपासे अभूता। आभ्यामप्रजानीति, सदेह ब्रवीणास्तेवां देवता स्वाभजाम्येतासुभागिन्यो करोमीति। तस्माद्यस्यैकस्यैचित् देवतायै अभिर्गृह्यते। भागिन्यामेवाशना विपासे भवतः। इति द्वितीयः खण्डः।
वर्णिवेशरमणीयदर्शनं मन्दहासञ्चिराजनाम्बुजं पूजितं सुरनरोत्तमैर्मुदा धर्मनन्दनमहं विचिन्तये। शास्त्री तृतीय वर्षे उपनिषत् अध्ययनं पाठ्यक्रमे वर्तते। तत्र अस्मिन् वर्षे ऐतरेयोपनिषत् एवञ्च तैत्तिरीयोपनिषत्। वेदान्तश्च स्वामिनारायणवेदान्तः। अतः तत्र गोपालानन्दस्वामिभिः अनुगृहीतं सुबोधिनी भाष्यं पाठ्यक्रमे भवति। भारतं भायामृतं। भा नाम प्रकाशः, प्रकाशे रतम्। अयं प्रकाशः ज्ञानस्य प्रकाशः। ज्ञानस्य प्रकाशे निरन्तरम् अनुवर्तमानम् इदम्, अतः भारतम्। तर्हि ज्ञानं किं तत् चेत् वेदः एव ज्ञानं। वेदशब्दः एव विदज्ञाने इति धातुना उत्पन्नः। अतः वेदराशिः नाम ज्ञानराशिः। अत्यन्तं विपुलं विस्तृतं च वेदसाहित्यं। तस्य चतुर्धा विभागञ्च कृत्वा शाखाभेदेन अस्मत्कृते अध्ययनसौविध्यञ्च प्रकल्प्य अनुग्रहमकरोत् व्यासः। बादरायणः, व्यासः, महर्षिः। अतः व्यासः वेदं व्यस्तः, व्यस्तत्वात् अयं व्यासः। वेदस्य सम्पूर्णरूपेण विभज्य विस्तृतं कृत्वा अस्मत्कृते ज्ञानराशेः स्वीकारार्थम् अध्ययनार्थम् एकम् आनुकूल्यं व्यकल्पयत्। अतः अयं व्यासः महर्षिः। केवलम् अनेन विभागेन शाखानाम् उच्चारण अनुच्चारणेन अध्ययनेन पूर्णम् अध्ययनं भवितुं नार्हति इति तदुपब्रह्मणरूपेण 18 पुराणानामपि पूर्णरूपेण अनुग्रहम् अस्मत्कृते अकरोत्। तद्बलेन वयं वेदस्य अर्थानुसन्धानं भाष्यकाराणां भाष्यम् अनुसृत्य अवगन्तुं शक्नुमः। तत्रापि ज्ञानसाररूपेण ब्रह्मविषयकज्ञानं यद्वर्तते तत् वेदस्य अन्तभागे भवति इति कृत्वा तत्र संहिता, ब्राह्मणम्, आरण्यकम्, उपनिषत् इत्येवं रूपेण विभज्य तत्र उपनिषद्भागः वेदस्य अन्तभागो भवति। यत्र च साररूपस्य परमपुरुषस्य परमात्मनः ज्ञानं विस्तारितं भवति, अनुगृहीतं भवति। तदनुसन्धानप्रकारादिकम् उपासनप्रकारादिकं सर्वं तत्र उपदिष्टं भवति इति कृत्वा तत्तादृश उपनिषद्भागः साररूपः भागः। ताश्च उपनिषदः अष्टोत्तरशताधिकाः असङ्ख्याः, मुख्याः 800। तत्रापि साररूपेण प्रमुखाः 10। एताः उपनिषदः भिन्नभिन्नवेदेभ्यः एव उद्धृताः, उपात्ताः।
अतः यस्माद् वेदात् यस्याः उपनिषदः उद्धरणमभवत् तस्य वेदस्य शान्तिमन्त्रः एव अस्याः उपनिषदः तस्याः उपनिषदः शान्तिमन्त्रो भवति इत्यादिरूपेणापि वयम् आलोकयामः। यथा केनोपनिषत् सामवेदीया उपनिषत्, अतः तत्र शान्तिमन्त्रः इत्याकारकः यो वर्तते सः भिन्नरीत्या भवति। कृष्णे यजुर्वेदे भवति इत्येवं रूपेण भवति चेत् तदानीं शक्नोमित्यस्य वरुणः सहनावतु इत्यादयः शान्तिमन्त्राः भवन्ति। कौशीतक्युपनिषत्, ऐतरेयोपनिषत्, सामवेदीया उपनिषत्, अतः वाङ्मे मनसि प्रतिष्ठिता मनो मे वाचि प्रतिष्ठिता इत्यादिरूपेण तत्र शान्तिमन्त्रो भवति। शुक्लयजुर्वेदः भवति चेत् पूर्णमदः पूर्णमिदम् इत्याकारकः मन्त्रः शान्तिमन्त्रः भवति, काण्वशाखायामपि माध्यन्दिनीशाखायाम्। एवं तत्र तत्र उपनिषदनुकूलरूपेणैव ते शान्तिमन्त्राः भवन्ति। ते शान्तिमन्त्राः अस्माभिः अनुसन्धेयाः, तदाधारेणैव अस्माभिः तत्र अग्रे उपनिषद्भागः अध्येतव्यः। एवं रूपेण अत्र इदानीम् अस्मत्कृते पाठ्यक्रमरूपेण लब्धा उपनिषत् ऐतरेयोपनिषत्, यत्र च आत्मषट्कम् इत्येवं रूपेण अध्यायषट्कम् इत्याकारकं पाठ्यग्रन्थरूपेण भवति। आरण्यकोपनिषद् भवति, ऐतरेय आरण्यकोपनिषद् भवति। एषा आरण्यकस्य अन्तभागे उपदिष्टा एषा उपनिषत्। अतः तत्र शान्तिमन्त्रः वाङ्मे मनसि प्रतिष्ठिता इत्यादि भवति। वाक् मे मनसि प्रतिष्ठिता स्थिरा, वागस्ति खलु, सा वाक् मनसि स्थिरा भवेत् इति चेत् मनोनुकूला भवेत्। नाम मनाधीना वाग् भवेत्। मनसि यच्चिन्त्यते तदेव खलु उच्यते अस्माभिरपि। हम भी बोलते हैं कि आपका वाणी आपका मन को बताता है। यहाँ वाणी विलासः तेनैव ज्ञायते भवतां मनसि किं वर्तते इति। कदाचित् नियन्त्रणं करोति चेदपि मुखात् परिच्युतं भवति, तदानीं ज्ञायते इनका मन में क्या है। इसलिए बोलते हैं हम थोड़ा कुछ बात करके देखेंगे। हाँ, एना मन में शू छे खबर पड़ी जाए। अतः वाग अस्ति खलु, सा वाक् मनसि प्रतिष्ठिता। मनो मे वाचि प्रतिष्ठिता। एवं मनः अपि वाची एव प्रतिष्ठिता भवति। मनसि यद्वर्तते तच्चिन्तनं वाग्द्वारा एव बहिः विनिसृतं भवति। वाङ्मे मनसि प्रतिष्ठिता मनो मे वाचि प्रतिष्ठिता आविराविर्महेधि मे एधि। अतः अनयोः द्वयोः सम्बन्धः अस्माकम् उन्नत्यै भवेत्। अनयोः द्वयोः सङ्गमः मम एधवृद्धौ वृद्ध्यये नाम उन्नत्यै भवेत्। तथा अस्मत्कृते अनुग्रहं करोतु इति प्रार्थये। मेरा मन और वाक दोनों का संबंध ऐसा ओतप्रोत होते हुए
मेरा उन्नति हो जाए, ऐसा प्रार्थना करते हैं। अतः सर्वथा अस्माकं वाणीविलासः मङ्गलमयः एव भवेत्। मङ्गलमयः तदानीमेव भवति यदा च मनसि चिन्तनमपि मङ्गलमयं भवति। परस्परं भावयन्तः श्रेयः परमवाप्स्यथा। मनः अपि मङ्गलमयं, वागपि मङ्गलमयं, तर्हि आत्मनः उन्नतिः निश्चिता। आविराविर्म एधि, मे एधि, मम अभिवृद्धि। आविराविर्म एधि। आगे वाङ्मे मनसि प्रतिष्ठिता, मनो मे वाचि प्रतिष्ठितम्। आविराविर्म एधि। वेदस्य महाणीस्थः। वेदस्य श्रुतेः साररूपं यत् तत्त्वं वर्तते तत् सम्पूर्णरूपेण अनुग्रहरूपेण मत्कृते भूत्वा मम वृद्धिः भवेत्। आविराविर्म एधि वेदस्य वाणीस्थः श्रुतं मे मा प्रहासीः। वेदे साररूपेण विद्यमान परब्रह्मस्वरूपादिकं निखिलमपि मयि निश्चलरूपेण वितिष्ठितं भवेत्। तदानीमेव मदीयं मनः कदापि कालुष्यं न प्राप्नोति, चिन्तनमपि उत्तमं भवति, वाग्व्यवहारोऽपि तत्तादृशः उत्तमः एव भवति। आविराविर्म एधि वेदस्य महाणीस्थः श्रुतं मे मा प्रह। तदर्थं किं कर्तव्यम्? अध्ययनं कर्तव्यम्। अध्ययनं कथं भवति? उपदेशपरम्परया प्राप्तं भवति। यदा च आचार्याः उपदिशन्ति, वेदस्य मन्त्रस्य अनुग्रहं कुर्वन्ति, उपदेशादिपरम्परया अनुग्रहं कुर्वन्ति, अर्थानुसन्धानं कारयन्ति, तदानीमेव अस्मत्कृते तत् प्राप्तं भवति। अतः श्रुतं यद्भवति मया आचार्यमुखात्, गुरुमुखात्, ऋषिमुखात्, तत् सर्वमपि पूर्णरूपेण रक्षितं भवेत्। इतः आगतं ततः निर्गतम् इत्येवं रूपेण भवति चेत् तेन किमपि प्रयोजनं नास्ति। अतः यत् श्रुतम् अहमपि ज्ञानेन शृणोमि, अवधानेन शृणोमि, तथापि तत्तु स्थिरं तु भवेत् खलु। तत् मदधीनं नास्ति। यदा च परमपुरुषः तत्तादृशीं सामर्थ्यं शक्तिं मत्कृते अनुगृह्णाति, तदानीमेव अहं श्रुतम् अर्थं स्थिरं स्थापयितुम् अर्हामि, वारं वारम् आलोडनं कर्तुम् अर्हामि, अवधारणं कर्तुम् अर्हामि। अतः भगवन्तमेव प्रार्थयते। उपनिषत्सु योऽयं परमपुरुषः प्रकाश्यमानः वर्तते, अभिधीयमानः वर्तते, तमेव प्रार्थयते। श्रुतं मे मा प्रहासीः। हा गतिनिवृत्तौ नाशः, हानिः, मा प्रहासीः, प्रकर्षेण तस्य हानिः सर्वथा न भवेत्, तथा मम रक्षां कुरुष्व। श्रुतं मे मा प्रहासीः। अनेनाधीतेन अहोरात्रान् सन्दधामि। तो हि श्रुतं तदानीमेव स्थिरं तिष्ठति यदा अहं वारं वारं तस्य आलोडनं करोमि। श्रुतं
छात्रः अध्ययनं कर्तुं वर्गम् आगच्छति, आगत्य अधीते अध्ययनानन्तरम् उत्तरावलोकनं न करोति तर्हि स्थिरं न तिष्ठति, व्यपगच्छति। अतः स्पष्टयति किमिति, यत् श्रुतं तेनैव मदीयम् अहोरात्रादिकम् अनुसन्धानेन गच्छेत्। श्रुतं मे मा प्रहासीः अनेनाधीतेन अहोरात्रान् संदधामि। अहः रात्रिः इति काल व्यवच्छेदमेव न स्यात्, काले व्यवच्छेदमेव न स्यात्, तथा तस्य अनुसन्धानं करोमि, करवाणि, तथा मत्कृते अनुग्रहं करोतु। अनेन अधीतेन अहोरात्रान् नाम सम्पूर्णं दिनं सम्यक् दधामि, धारणं करोमि, तथा मत्कृते अनुग्रहं करोतु, तदानीमेव स्थिरं तिष्ठति। यतोहि उपदिश्यमानं तु ब्रह्मतत्त्वं, परमपुरुषतत्त्वं, तस्य ध्यानमपेक्षितं। ध्यानं च तैलधारापदविच्छिन्नस्मृतिसन्ततिरूपं, मध्ये विच्छित्तिर्भवति चेत् तदानीं स्थिरसन्ततिः न भवति, अनुसन्धानम् अपगच्छति, परब्रह्मानुसन्धानं न भवति। अतः तथा अनुसन्धानं मत्कृते भवेत् खलु, तदर्थमपि भवानेव मत्कृते अनुग्रहं कुरुष्व। अहोरात्रां संदधामि, व्रतं वदिष्यामि, सत्यं वदिष्यामि। तदर्थं मयि व्रतं भवेत्। किं व्रतं? ऋतव्रतं, सत्यव्रतं। सत्यमेव अहं सर्वदा व्रतरूपेण उपादाय स्थिरो भवेयं मदीये जीवने, तथा मत्कृते अनुग्रहं करोतु। ऋतं वदिष्यामि, सत्यं वदिष्यामि, यथा कथमपि मम रक्षां करोतु। नाम यथा मत्कृते सततं तस्य परब्रह्मतत्त्वस्य अनुसन्धानं भवेत्, तथा मत्कृते मम रक्षां करोतु, अवतु मां। न केवलं मम रक्षा, यः मत्कृते वक्ति, अनुगृह्णाति, उपदिशति, तं तु अतिशायितरूपेण रक्षां कुरुष्व। यदि सः न वदति तर्हि अवगन्तुमेव न प्रभवामि। एकवारं चिन्तनं कुर्वन्तु। अध्ययनम् इत्याकारक अध्ययनप्रणाली एव लोके न भवति तर्हि अस्माकीना स्थितिः का भवेत्? चिन्तयितुमपि न शक्यते। केवलं वयम् अध्ययनेनैव अन्येभ्यः भिन्नाः। यदि अध्ययनमेव नास्ति तर्हि अस्माकं स्थानं किं स्यात्? अस्माकम् अवसानमेव खलु, नाश एव, प्राणिवत्, कीटजन्मवत् खलु भवति। विवेकः अस्ति, चिन्तनं भगवता अनुगृहीतं, पठितम्, उक्तं किमपि वयम् अवगन्तुं शक्नुमः, तदनुगुणं वयं वर्तितुं शक्नुमः। एतत् सर्वम् अस्मासु वर्तते इति कृत्वैव वयम् अन्येभ्यः सर्वथा भिन्नाः, ज्येष्ठाः, गरिष्ठाः, उत्तमाः, योग्याः, भगवदनुकूलाः, भगवदनुग्रहपात्रिणः। अन्यथा कथं भवेम? अतः वक्ति यस्य परस्तादस्मत्कृते एतादृशं ज्ञानं समवाप्तं तत्तादृशानामपि रक्षणं परमपुरुषः करोतु। अवतु मां, तं तु अतिशयेन रक्षणं करोतु। अवतु वक्तारम्, अवतु वक्तारम्। अतः अस्मदपेक्षयापि
अस्मत् परंपरायाः पूर्वपरंपरायाः रक्षणमेव वयं कामयामहे। पूर्वपरंपरा रक्षिता इति चेत् अस्मदानन्तरिकाः अपि पूर्वपरंपरां रक्षितुमेव भगवती प्रार्थनां कुर्वन्ति। अतः वयमपि रक्षिताः। अतः अवतु वक्तारं नाम अविच्छिन्नध्यानसन्तत्या परमपुरुषस्य अनुसन्धानेन पूर्वजानां परिरक्षणमभूत् चेत् तेषाम् उपदेशेन वयमपि रक्षिताः भवामः। तेषाम् अनुग्रहेण वयमपि ब्रह्मचिन्तनं कर्तुं शक्नुमः, परमपुरुष अनुसन्धानं कर्तुं शक्नुमः, अधीतं धारयितुं प्रभवामः। अतः तदपि प्रार्थयते अवतु माम् अवतु वक्तारम् इति द्विरुक्ति द्विवारं। मन्त्रसमाप्तिः इति नास्ति खलु, आरम्भः एव। अतः अतिशायितरूपेण आचार्यस्य रक्षणं करोतु, गुरोः परम्परायाः रक्षणं करोतु। अत एव एषा परम्परा अनूचाना परम्परा। अत एव एषा परम्परा आदिरहिता सनातना परम्परा। अतः सनातना आदिरहिता तस्य जन्म एव नास्ति, नाशः कथम्? अतः सनातनपरम्परायाः कदापि कथमपि विनाशः भवितुमेव नार्हति। तत्तादृशरूपेणैव प्रार्थना अस्माभिः विधेया इति तु अत्र समुपदर्शयति। तत्तादृशोऽयं मन्त्रः प्रथमः अयम् उपनिषन्मन्त्रः। उपनिषदि भिन्नभिन्नरीत्या उपदेशक्रमः भवति। विषयस्तु एक एव, ब्रह्मैव, ब्रह्मोपदेशमेव करोति। तत्र बोधक्रमः उपनिषत्सु भिन्नभिन्नरीत्या भवति। साक्षात् परमपुरुषस्य तत्त्वोपदेशं कुर्वन्ति, कुत्रचित् प्रश्नप्रतिवचनमुखेन भवति, कुत्रचित् संवादरूपेण भवति। प्रश्नप्रतिवचनमुखेन इति चेत् शिष्याः प्रश्नान् पृच्छन्ति, तत्प्रत्युत्तररीत्या ब्रह्मोपदेशं करोति। तदनुगुणरीत्या इदानीं देशभाषास्वपि वयं तत्तादृशम् उपनिषदर्थतत्त्वस्य उपदेशपरम्परादिकं वयम् आलोकयामः। अत्रापि एवमेव विभिन्नरीत्या उपनिषदः नाम परमपुरुषस्य उपदेशक्रमः परिदृश्यमानः भवति। साक्षादुपासनक्रमः उपदिश्यते, जगत्सृष्ट्यादिकमपि उपदिश्य उपासनक्रमम् उपदिशति। अतः कुत्रचित् उपनिषत् विस्तृता भवति। प्रधानरीत्या उपनिषत् इति चेत् बृहदारण्यकोपनिषत्, छान्दोग्योपनिषत्। तदनन्तरिका प्रधाना उपनिषत् इति चेत् एषा ऐतरेया उपनिषत्, एवञ्च कौशीतकी उपनिषत्। यद्यपि दशोपनिषत्सु कौशीतक्याः गणना नास्ति, तथापि कौशीतकी तु प्रधाना एव भवति। तत् कथं निश्चीयते इति चेत् प्रस्थानत्रये भाष्यकाराः सर्वेपि शङ्कररामानुजमध्वनिम्बार्कवल्लभप्रभृतयः सर्वेपि छान्दोग्यबृहदारण्यकयोः एव विचारादिकम् अधिकादधिकरूपेण कृत्वा उद्धरणादिकं कृत्वा ब्रह्मोपदेशं कुर्वन्ति। विषयवाक्यरूपेण उपादाय चर्चादिकं कुर्वन्ति, विचारविमर्शादिकं कुर्वन्ति। अतः तयोः प्राधान्यं। तदनन्तरं कौशीतकीवाक्यम् ऐतरेयवाक्यमेव अधिकरूपेण उद्धरणं कृत्वा विचारं कुर्वन्ति। अतः तयोः तदानन्तरिकत्वं। तदन्ते एव अन्यासाम् उपनिषदाञ्च प्रधानरूपेण उद्धरणादिकं क्रियते। परन्तु विशिष्टाद्वैतसिद्धान्ते सम्पूर्णः वेदः एव विषयवाक्यं, वेदस्यैव विचारः।
वेदः एव ब्रह्म उपदिशति इत्येव विचारः। पूर्वकाण्डे कर्मणः उपदेशः, उत्तरकाण्डे ब्रह्मोपदेशः इत्येवं रूपेण विभागः नास्ति। यद्यपि तत्र कर्मप्रधानरूपेण उपदिष्टं भवति, अत्र ब्रह्मप्रधानरूपेण उपदिष्टं भवति, परन्तु उभयत्रापि उपदिश्यमानं ब्रह्मैव। ब्रह्म इति चेत् किं? ज्ञानम्। उत्तरकाण्डे ब्रह्मोपदेशः इति चेत् ज्ञानोपदेशः, पूर्वकाण्डे कर्मोपदेशः इति चेत् क्रियाकलापस्य उपदेशः। क्रियाकलापेन आराध्यः कः? परमपुरुषः एव। ज्ञानेन आराध्यः कः? उपास्यः कः? परमपुरुषः एव। अत्र कर्मणा उपास्यः, अत्र ज्ञानेन उपास्यः। अतः उपास्यं किमभूत्? एकमेव अभूत्। अतः सम्पूर्णं वेदसाहित्यम् एकं शास्त्रं। किं शास्त्रं? ब्रह्मशास्त्रं। कीदृशं ब्रह्मशास्त्रं? परमपुरुषशास्त्रं तत्। परमपुरुषस्य परब्रह्मतत्त्वस्यैव उपदेशः सम्पूर्णे वेदे क्रियते। संहितायां वा भवेत्, ब्राह्मणे वा भवेत्, आरण्यके वा भवेत्, उपनिषत्सु वा भवेत्, सर्वत्रापि उपदेशः परमपुरुषस्यैव। अत्र कर्माराध्यत्वेन, अत्र ज्ञानाराध्यत्वेन। अतः पूर्वकाण्डः उत्तरकाण्डः इति चेत् केवलं ग्रन्थेषु अध्यायभेदः भवति खलु, पादभेदः भवति खलु, तथा भेदः। वेदः एक एव, वेदे विषयः परमपुरुषः एव। अत्र कर्माराध्यत्वेन परमपुरुषस्य प्रतिपादनम्, अत्र ज्ञानाराध्यत्वेन परमपुरुषस्य प्रतिपादनम्। अतः सम्पूर्णः वेदः ब्रह्मविषयकः एव। अतः एकं शास्त्रमिदम् इति वयं सर्वेपि विशिष्टाद्वैतिनः ऐककण्ठ्येन उपपादयामः। अतः रामानुजार्यैः वेदान्तभाष्यम् उपनिषद्भाष्यमेव न लिखितम्। आवश्यकता नास्ति। लेखनीयं चेत् सम्पूर्णवेदस्यैव भाष्यं लेखनीयम्। अतः किं कृतं? यत्र यत्र वाक्यस्य विचारः अपेक्षितः, उपपादनम् अपेक्षितं, तत्तद्वाक्यानाम् उद्धरणं कृत्वा तस्य अर्थानुसन्धानं। यत्र विप्रतिपत्तिः भवति तत्रैव खलु उपपादनीयं, तावता अलम्। अतः तैः आचार्यैः उपनिषद्भाष्यप्रस्थानत्रयमध्ये उपनिषद्भाष्यं न लिखितम्, अपि तु वेदार्थसङ्ग्रहः इति ग्रन्थः लिखितः। तत्र पश्यन्तु, वेदान्तार्थसङ्ग्रहः अपि न, वेदार्थसङ्ग्रहः। वेद एव सम्पूर्णरूपेण विषयः। अतः तस्य अर्थस्य योऽयं सङ्ग्रहः, विप्रतिपत्त्यादिकम् अप्रतिपत्त्यादिकं यत्र भवति तद्वाक्यादिकम् उद्धृत्य तेषाम् अर्थानुसन्धानेन अन्यत् सर्वमपि उपपादितमेव भवति। अतः सम्पूर्णं वेदराश्यादिकम् उपपादनीयमिति नापेक्षितम्। अतः तैः वेदार्थसङ्ग्रहः व्यरचि, वेदान्त अर्थसङ्ग्रहः न कृतः, वेदान्तभाष्यमपि न विलिखितं। परन्तु अनन्तरकाले आचार्यैः वेदस्य अन्तभागभूत उपनिषद्वाक्यानां विचारादिकं श्रीभाष्यादिषु यत्र यत्र कृतं, श्रीभाष्ये एवञ्च गीताभाष्ये च वेदार्थसङ्ग्रहे च यत्र यत्र विचारादिकं कृतं तत्सर्वं सङ्कलय्य तदाधारेण सर्वासामेव उपनिषदाम् एकं सङ्ग्रहं भाष्यं रङ्गरामानुजमुनिभिः अनन्तरकालिकैः विलिखितं। यद्यपि प्रस्थानत्रय भाष्यम् इत्येवं रूपेण किञ्चित् उपलब्धं भवेत्, तत् आचार्यरामानुजैः उपपादितप्रीत्या एव भवेत्, तद्विरुद्धं न भवेत् कुत्रापि, तदनुगुणमेव भवेत्। अतः श्रीभाष्यादिषु उपदिष्टप्रक्रियादिकम् आलोक्य तदाधारेणैव तदनुगुणत्वेन रूपेणैव तद्भाष्यमपि विलिखितम्। अतः तद्भाष्यं रङ्गरामानुजभाष्यं प्रकाशिकाभाष्यम्।
तदनन्तरम् अन्यैरपि आचार्यैः स्वस्वसम्प्रदायानुगुणत्वेनापि भाष्यादिकं विलिखितम्। तन्मध्ये एका प्रतिपदार्थदीपिका एषा, अपरा सुबोधिनी या च इदानीम् अस्मत्कृते यश्च अस्मत्कृते पाठ्या च इदानीम् अस्मत्कृते पाठ्यक्रमरूपेण वर्तते। गोपालानन्दस्वामिभिः अनुगृहीता सुबोधिनी एषा। एवम् अन्यैरपि आचार्यैः रामानन्दस्वामिभिः रामानन्दसम्प्रदायानुगुणत्वेन रूपेण भाष्यस्य आरचनं कृतम्। अतः तद्भिन्नरूपेण विद्यमानभाष्यादिकमपि निखिलं सङ्कलय्य एकत्र प्रकाशनं विशिष्टाद्वैतसिद्धान्तानुगुणरूपेण विद्यमानं निखिलं भाष्यं संगृह्य अत्र प्रकाशितम्। अत्र इदानीं तु ऐतरेयोपनिषत् भाष्यम्। ऐतरेयोपनिषत् ऐतरेय आरण्यकम् इति अति विस्तृतम् आरण्यकम्। तत्र आत्मषट्कमिति एकः भागः। तस्यैव भाष्यं रङ्गरामानुजार्यैः विहितम्। यतोहि आचार्यैः अपि वेदार्थसङ्ग्रहे आत्मषट्कवाक्यादिकमेव उद्धृत्य व्याख्यातम्। अन्यत् तु अपेक्षितं नास्ति, सामान्यरूपेण वर्तते। कर्माराध्यब्रह्मस्वरूप उपपादकत्वेन इव रूपेण इव अधिकं भवति इति कृत्वा तत् न व्याख्यातम्। केवलं शङ्कराचार्यैः मध्वाचार्यैः सम्पूर्णस्य व्याख्यानं कृतम्, परन्तु अन्यैः कैश्चिद्भिरपि तन्न कृतम्। अत्रापि सुबोधिन्यामपि केवलम् आत्मषट्कस्यैव व्याख्यानं। रामानन्दसम्प्रदाये अपि रामानन्दभाष्यम् इत्येवं रूपेण विद्यमानं यद्वर्तते तत्रापि तावदेव वर्तते। कूरनारायणभाष्यमपि तावतामेव वर्तते, आत्मषट्कभागस्यैव वर्तते। अतः स च भागः अस्मत्कृते इदानीं पाठ्यक्रमरूपेण उपात्तः। तत्र अध्यायद्वयम् उच्चारण अनूच्चारणरूपेण तु पाठितम्। प्रथमाध्यायः प्रथम आत्मषट्कमध्ये आत्मस्वरूपमध्ये प्रथमम् आत्मस्वरूपम् अनन्तरं द्वितीयम् आत्मस्वरूपम् इत्येवं रूपेण तस्य निरूपणप्रक्रियादिकं भवति। तत्र इदानीं प्रथमम् अध्यायरूपेण खण्डरूपेण विद्यमानम् अस्माभिः आलोकनीयम्। उपनिषदः नाम तु ऐतरेयोपनिषद् इत्यस्ति। इतरायाः इदम् ऐतरेयम् इत्येवं रूपेण भवति। इतरया साक्षात्कृतम् अतः ऐतरेयम्। तर्हि इतरा इति का? इतरा इति कदा भवति? कदाचित् मुख्या एका भवति चेत् अनन्तरम् इतरा इति भवति। तर्हि मुख्या काचित् भवेत्, तदानीमेव इतरा इति काचन अस्माभिः उपपाद्यमाना भवति। तर्हि इतरा इति चेत् सा तु स्त्री अभूत्। स्त्रीणा साक्षात्कृता एषा उपनिषद् इति खलु भवति। स्त्रिया साक्षात्कृता इति। स्त्रीणां तु वेदे अधिकारः एव नास्ति। शास्त्रमपि वक्ति स्त्रीशूद्राणाम् अनधिकारः, मनुस्मृतिरपि वक्ति। अतएव वयं वेदस्य उपदेशं स्त्रीणां कृते न कुर्मः, त्रैवर्णिकभिन्नानां कृतेपि उपदेशं न कुर्मः। एवमेव प्रक्रिया वर्तते।
तर्हि अत्र तु दृश्यते खलु इति चेत् सत्यं स्त्रीशूद्राणाम् अनधिकारः इति सामान्यनियमः। नियमः तदानीमेव नियमो भवति यदा विशेषः भवति। एक्सेप्शन् अस्ति चेदेव रूल् भवति। कुत्रचित् एक्सेप्शन् भवति। नाम सामान्यरूपेण सर्वासां स्त्रीणां कृते वेदोपदेशः निषिद्धः। सामान्यरूपेण सर्वेषां त्रैवर्णिकभिन्नानां कृते वेदोपदेशः निषिद्धः। विशिष्टरूपेण ते कदाचित् अधिकारिरूपेण भवन्ति चेत् ते तत्तादृशं साक्षात्कर्तुम् अर्हन्ति। तथा अत्रापि एवं। यतोहि श्रुतिरेव स्मृतिरेव यस्यां स्मृतौ स्त्रीशूद्राणाम् अनधिकारः इत्युच्यते तस्यामेव स्मृतौ स्त्रीणां स्थानमेव अत्यन्तम् उन्नतरूपेण उपपाद्यते। यत्र नार्यस्तु पूज्यन्ते रमन्ते तत्र देवताः। नारीणां पूजा भवति चेत्, गौरवं भवति चेत्, आराधनं भवति चेत् तत्र देवताः अपि सुप्रीताः भवन्ति। एवञ्चेत् तासां कृते स्थानं कथं न प्रदातुं शक्यते। ताः पूज्याः एव। पूज्या तदानीमेव भवति यदा सा किमपि योगदानादिकम् उत्तमरूपेण दातुमर्हति। गृहादिष्वपि सर्वत्रापि एषः उपासनं तदानीमेव कर्तुमर्हति यदा सा सम्पूर्णरूपेण उपकरणसम्भारान् अनुगृह्णाति। गृहे उपकरणसम्भारादिकमेव योग्यरूपेण न भवति तर्हि एषः उपासनं कथं कुर्यात्? कर्तुमेव न शक्नोति। उपासनं यस्य कस्यापि भवति, कदाचित् अर्थस्यापि उपासनं कर्तुं न शक्नोति। भगवदुपासनादिकमेव मुख्यरूपेण कर्तव्यं चेदपि तासाम् अनुग्रहविशेषः सहयोगविशेषः पूर्णरूपेण भवेत्, न चेत् भवितुमेव नार्हति। अतः यत्र ताः पूज्यन्ते तत्रैव देवताः रमन्ते। अन्यत्र देवतादीनां रमणं नास्ति। आनन्देन देवताः अनुग्रहं न कुर्वन्ति नारीणां पूजनं नास्ति चेत्। अतः तर्हि अधिकारः नास्ति वा स्त्रीणां कृते इति चेत् उत्तमस्त्रीणां कृते अधिकारो वर्तते। तादृश उत्तमस्त्रीणां मध्ये इतरापि आयाति। मैत्रेयी आयाति, ऊर्वशी, गार्गी, वाचक्नवी, सुलभा, मैत्रेयी, प्रतिपोथी, प्रातिथेयी इत्याद्याः बह्व्यः स्त्रियः मुख्याः भवन्ति। अतः तासां स्त्रीणां कृते, उत्तमस्त्रीणां कृते अधिकारोऽस्ति। ते अधिगच्छन्ति, तेनैव वयं ज्ञातुं शक्नुमः ताः उत्तमाः स्त्रियः इति। प्रयत्नं कृत्वा इत्येवं रूपेणापि नास्ति। पूर्वजन्मसंस्कारादिनापि ते ताः आप्नुवन्ति। सामान्यरूपेणापि भवन्तः द्रष्टुं शक्नुवन्ति। गृहादिषु, ब्राह्मणगृहादिषु गौराणी, ब्राह्मणी, ब्राह्मणमातरः गृहे यत् पूजादिकम्, आराधनादिकं, भगवदनुसन्धानादिकं, पाठप्रवचनादिकं भवति तदाधारेणैव तस्य केवलम् इतस्ततः गमनादिना श्रवणमात्रेणैव बहूनां विषयाणाम्
आपाततः सामान्यरूपेण अधिगमः भवति। कदाचित् सन्देहो भवति चेत् तत् सन्देहसन्दर्भेऽपि भवता पूर्वदिने एवं रूपेण पाठितमासीत् इति उद्धृत्यापि उक्त्वा संशयपरिहारादिकमपि कारयन्ति। पूर्वतनाः मातरः, माता, मातामही, पिता, पितामही, प्रपितामही इत्येवं रूपेण याः भवन्ति गृहे ताः वदन्ति अपि न भवता पितामहेन एवमेतस्मिन् सन्दर्भे प्रतिपाद्यमानमासीत्, अतः तदनुसन्धानं विधाय एतद्वाक्यस्य अर्थानुसन्धानं भवता कर्तव्यम् इत्यादिरूपेण अपि गृहादिषु उपपादयन्ति। आचारव्यवहारादिविषये तु सामान्यरूपेणैव उपपादयन्ति। अतः ब्राह्मणस्त्रीणां गृहे विद्यमानस्त्रीणां पक्षतः अपि धर्मः, आचारः, शास्त्रं, ज्ञानम्, उपासनं निखिलमपि अनूचानरूपेण परम्परया परिरक्ष्यमाणमेव भवति। अतः तासां स्थानम् अनितरसाधारणम्, अतिशायितञ्च। अतः उत्तमस्त्रियः भवन्ति चेत् तासां कृते अधिकारवचनेन विनैव अधिकारः प्राप्तः भवति। उपदेशपरम्परादिकमपि नापेक्षितं, तथा ज्ञानं प्राप्तं भवति। पूर्वजन्मसंस्कारादिना तत्तादृशं ज्ञानादिकं प्राप्तं भवति। तदर्थम् उदाहरणरूपेणैव एषा ऐतरेयोपनिषत्। प्रियपत्नी याज्ञवल्क्यस्य मैत्रेयी, तस्य कृतेपि याज्ञवल्क्येन आत्मोपदेशः कृतः। तत्र आयाति जनकसभायामेव याज्ञवल्क्यं प्रति गार्गी पृच्छति, का सा गार्गी वाचक्नवी नामिका। यदूर्ध्वं याज्ञवल्क्य दिवो यदर्वाक् पृथिव्याः यदन्तराद्या वा पृथिवी यद्भूतं भवच्च भविष्यच्च इत्याचक्षते कस्मिन्नेतत् ओतञ्च प्रोतञ्च। ये जो दिख रहा है पृथ्वी, जल, आप इत्यादि सब किसका अधीन है, किसमें ओतप्रोत होके ये सब काम कर रहा है। तो बोलते हैं आकाशे यदोतंच प्रोतंच, आकाश ही है। देखो आकाश में ही है पृथ्वी, आकाश में ही है जल, आकाश में ही है वायु। अतः सर्वम् आकाशम् अस्तु, आकाशं कस्मिन् ओतं प्रोतम् इति पुनः पृच्छति सा याज्ञवल्क्या, सा वाचक्नवी गार्गी। कं याज्ञवल्क्यं सभायामेव, जनकसभायामेव पृच्छति। नाम जनकसभायां सा पृच्छति, नाम तावत्पर्यन्तं स्त्रीणां कृते, उत्तमस्त्रीणां कृते, ज्ञानिस्त्रीणां कृते अवकाशः आसीत्, राजसभायाम् आसीत्। अतः स्त्रीशूद्राणाम् अनधिकारः इत्याकारकः योऽयं नियमः सः न सामान्यनियमः, एष तु अपवादः। किमर्थं सामान्यनियमः इति चेत् सामान्यरूपेण ताः संसारव्यवहारे इत्यादिष्वेव व्यापृताः भवन्ति। अन्नपानादियोजनासन्दर्भे, पुत्रपौत्रादीनां परिरक्षणे, गृहव्यवस्थादिषु,
आरोग्य संरक्षणादिषु स्वच्छतादिदृष्टिषु सर्वत्र तत्रैव व्यापृताः भवन्ति अधिकाधिकरूपेण। एतादृशं चिन्तनं कर्तुं न शक्यते। भवन्तः अपि पश्यन्तु, यः पूर्णरूपेण क्रियायां रतः सः ज्ञाने तावतीं रुचिं न धरते, धर्तुमपि न शक्नोति। बोलते हैं मुझे काम से अलग करो પછી હું ભણું, હીરા ઘીસવા મને મોકલો છો તો હું કેવી રીતે ભણું? न किमपि कार्यम्। अतः कार्यव्यापृतिः ज्ञानस्य कृते अध्ययनस्य कृते अनुकूला न भवति। अतः सामान्यरूपेण कार्यव्यापृतौ विद्यमानाः इमे क्षत्रियाः, इमे वैश्याः धनार्जने प्रवृत्ताः अधिकं कर्तुं न शक्नुवन्ति। किञ्चित् ज्ञानम् अर्जयित्वा, यतोहि तावत् ज्ञानम् अपेक्षितमेव तेषां कृतेपि, येन ज्ञानिनां संरक्षणं कर्तुं शक्नुयुः। उत्तमज्ञानिनां ब्राह्मणानां रक्षणम् एते एव खलु क्षत्रियाः कुर्युः, एते एव खलु वैश्याः कुर्युः। ते ज्ञानस्य माहात्म्यमेव नावगच्छन्ति, तर्हि ते कथं तस्य परिरक्षणार्थं प्रयत्नरताः भवेयुः? इदानीं तदेव अस्ति। वैश्याः वा क्षत्रियाः वा सम्यक् रूपेण ज्ञानस्य अवधारणं, ज्ञानस्य माहात्म्यं स्थानं सम्यक् रूपेण नावगच्छन्ति। अतः तस्य रक्षणकरणे ते प्रवृत्ताः न भवन्ति। प्रजाप्रभुरूपेण विद्यमानाः इमे राजानः, तेषु ज्ञानं नास्ति। अतः परम्पराया आगतस्य अस्य वेदराशेः ज्ञानस्य परिरक्षणार्थं ते कटिबद्धाः न भवन्ति, न भवितुमर्हन्ति। कितना उनके लिए हम मदद करें? क्या इससे अच्छा है दूसरा कहीं भी पैसा लगावे तो जोदा हो जाएगा। माने सर्वेपि केवलं व्यापारे एव व्यापृताः, ज्ञानव्यापारेण ज्ञानार्जनेन तदभिवृद्धौ न। अतः ज्ञानव्यापारे ये आसन् ब्राह्मणाः तेपि ज्ञानस्य व्यापारे वर्तन्ते, बिस्नेस् मध्ये एव वर्तन्ते। एवं रूपेण अभूत् लोके। अतः यावत्पर्यन्तं माहात्म्यज्ञानं न भवति तावत्पर्यन्तं तत् परिरक्षणे प्रवृत्ताः न भवन्ति। पूर्वतनाः राजानः स्वतः अध्ययनरताः आसन्, अतः तत्परिरक्षणार्थं पाठशालादिकं विधाप्य, गुरुकुलादिकं विधाप्य, कलाक्षेत्रादिकं विधाप्य तत्परिरक्षणार्थं रताः आसन्। अतः तज्ज्ञानमपेक्षितं, तदानीमेव तत् कर्तुं शक्यते। एवञ्च एताः स्त्रियः व्यापारे व्यवहारे क्रियायां व्यापृताः, अतः अधिकं न कर्तुं शक्नुवन्ति। अतः तासां कृते नियमः अनधिकारः इति सामान्यनियमः एव, विशेषस्तु भवितुमर्हति। काश्चन योग्याः भवन्ति चेत् अधिगन्तुं शक्नुवन्ति। ब्राह्मणाः अपि सर्वे तु विद्याधिकारिणः न भवितुमर्हन्ति, नाम तेषां कृते अधिकारो अस्ति चेदपि ते प्रवृत्ताः भवितुं नार्हन्ति। अतः अनधिकारिरूपेणैव भवन्ति खलु। अतः स्पष्टयति बह्व्यः तादृशाः आसन्। अतः उपनिषत्सु स्त्रीणां कृते अत्यन्तं महत्तरं स्थानं वर्तते एव इति स्पष्टं भवति। अस्याम् उपनिषदि, ऐतरेय उपनिषदि इतरा तस्य पुत्रः ऐतरेयः, तस्य स्थानं कीदृशं तत् कीदृशम् इति वयम् आलोकयामः। तत् अग्रिमे वर्गे पश्यामः। जय श्री।